देवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकत्या देवदेवत्या जगद्गुणम्बिनः जगद्रक्षणार्थोतीर्णत्या श्रीमहालक्ष्मी गोदासमेत श्रीवेङ्कटेश्वरस्वा अपरूप वेङ्कटेश्वरस्वामिनः पाञ्चाह्निकृता पूर्वे रूपे सुशोभरणाम्नि अश्वत्थतोरणे ॐ लमिन्द्राय नमः। ॐ इन्द्रं वो विश्वः परिहवामहे जनेभ्यः अस्माकमस्तु केवलः तत्पार्श्वस्थितरत्नध्वजयोः ॐ कुमुदाय नमः। ॐ कुमुदाक्षाय नमः। तत्र कुम्भयो क्रमेण ॐ पूर्णाय नमः। ॐ पुष्कराक्षाय नमः इत्यावाक्याभ्यर्चयेत्। पूर्वध्वा उषतीरिव मातरः तस्मा अरङ्गमामभोजस्यक्षयाय जिन्वथ आपो जनेधातनः। स्नानं समर्पयामि। स्नानानन्तरं शुद्धा आचमनीयं समर्पयामि। वस्त्रार्थम् अक्षतां समर्पयामि। पवीतार्थमक्षतां समर्पयामि। दिव्यश्री चन्दनं समर्पयामि। गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां सादिवमह्वये श्रियं पुष्पैः पूजयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। धूपमाघ्रापयामि। ॐ मूर्धानं दिवो अग्निं पृथिव्या वै त्वा नरवृताय जातमग्न्यौ आचमनीयं समर्पयामि। नैवेद्यं यदा भागतः फलोपहारणे ततो दास्तानो मुञ्चन्वगोहसः। दीपौ दर्शयामि। अनयाध्यानावाहनादि षोडशोपचारपूजया आवाहिता पूर्वद्वारस्थितद्वारतोरणध्वजकुम्भादिदेवताः सुप्रीताः सुप्रसन्नाः वरदा भवन्तो। अत्र ऋग्वेदपठनं भवन्तः कुर्वन्त इति वेदविदौ प्रार्थ्य ॐ अग्निमीरे पुरोहितं यज्ञस्य देवमृत्युयोः होता आनन्दधातावम् हरिः ॐ स्वस्ति। देवताभ्यो नमः। हस्तयोः अर्घ्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। औपचारिकेण स्नानं समर्पयामि। ॐ आपोहिष्ठामयोपवस्थानभोज्ये दधातना महेराणाय चक्षते यो वश्योतमोदहस्तस्य भागे तेहनः उषतीरिव मातरः तस्मा अरङ्गमामभोजव्यानि समर्पयामि। तथा पुष्पैः पूजयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् भगवान् भवति। पुष्पैः पूजयामि। धूपमाघ्रापयामि। ॐ मूर्धानं दिवो अग्निं पृथिव्या वै त्वा नरवृताय जातमग्न्यौ समितो संनाचमत्यजनानामातन्नावासनञ्जनेन्द्रदेवाः धूपमाघ्रापयामि। दीपं सन्दर्शयामि। धूपदीपानन्तरं दुग्धा आचमनीयं समर्पयामि। नैवेद्यं यदा भागतः फलोपहारनैवेद्यं समर्पयामि। प्रोक्ष्या करक्ष्या ॐ या फलनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रदौ दास्तानो मुञ्चन्वगुम्भनः। पश्चिमद्वारस्य इत्यावाक्याभ्यर्चयेत्। पश्चिमद्वारस्य द्वारतोरणध्वजकुम्भादिदेवताभ्यो नमः। अर्घ्यपाद्याचमनीयस्नानवस्त्रयज्ञोपवीत गन्धाक्षतपुष्पधूपदीपोत्तर्याभरणाद्यलङ्काराः सर्वे नमस्यता सौभाग्यमस्ते दत्त्वा यादास्तं विपरेतना कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि। अथ पुष्पैः पूजयामि। धूपमाघ्रापयामि। ॐ मूर्धानं दिवो अग्निं पृथिव्या वै त्वा नरवृताय जातम् कविगो सम्राटमतिजनानां रोचनदाहनप्लावराणि कृत्वा ॐ या फलनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रदोषास्तानो मुञ्चन्वगुंहतः। ॐ देवस्य त्वादविदप्रदवेतेऽश्विनो बाहुभ्यां ओष्णोहस्ताभ्यामाददे मध्ये मध्ये पानीयं समर्पयामि। उत्तरापोषणं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। ताम्बूलं समर्पयामि। सुवर्णमन्त्रपुष्पा दक्षिणां समर्पयामि। ॐ अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः मङ्गलमहनीराजनदीपं सन्दर्शयामि। अनया ध्यानावाहनाजोडशोपचारपूजया आवाहिता उत्तर पश्चिमद्वारस्य तद्वारतोरणध्वजकुम्भादिदेवताः सुप्रीताः सुप्रसन्नाः वरदा भवन्तो। अत्र सामवेदवदनं भवन्तः कुर्वन्ते वेदविदौ प्रार्थ्य ॐ अग्नाय आहिवीतये स्वस्ति। अधात्तरद्वारस्य तद्वाराः सुमङ्गलीरियं मदो निवासोतमे नमस्यत सौभाग्यवस्ते तत्त्वायातः संविपनेतना आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः हृदास्तपुण्डरीकानि समुद्रस्य गृहा इमे कुङ्कुमानि परिमलद्रव्याणि समर्पयामि। अथ पुष्पैः पूजयामि धूपमाग्रापयामि। ॐ मूर्धानं दिवो अग्निं पृथिव्या वै ईश्वानरमृताय जातमन्यो कविगोतं दातमसि जनानामासन्नापात्रं जनयन्त देवाः दीप्यस्वजातवेदो भग्नन्निरसिंहमा दीपं दर्शयामि धूपदीपान्तरदुःखात्मनीयं समर्पयामि। नैवेद्यं यदा भागतः फलोपहारनैवेद्यं समर्पयामि। या फलगीर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पतिप्रदोषास्तानो मुञ्चन्वगोहकः प्रोक्ष्या परिशिष्या रोचनादाहनप्रावणादिदुरभिमुद्रयामृतिया ॐ देवत्वत्वादविदप्रदवेश्विनोर्बाहुभ्याम् ओष्णोहस्ताभ्यामादधे मध्ये मध्ये मामीयं देवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डराधनं करिष्ये इति सङ्कल्प्य ॐ येन देवास्तेन पवित्रो यतोऽध्यामगौशरण्मयो तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्तुनीति सहमापुनातो यवो राजा ऊर्जयन्त्या पुनातो प्राच्यां चिरस्तवाख्यातं बाहुयुग्मं विवश्येत्यग्निमावाह्या ॐ यं वायवे नमः इत्यग्निमुद्दीप्य आर्द्रपाणिना नखपृष्ठमदर्शयन् ॐ ह्रां दत्तार्चिहृदयाय नमः। ॐ ह्रीं सत्यमूर्णाय चरते स्वाहा। ॐ ह्रूमुच्चिष्टपुरुषाय घायि वजट। ॐ ह्रीं धूमव्यापिने कवचाय गौ। ॐ ह्रौं सप्तयुग्माय नेत्राभ्यां वजट। ॐ ह्रः धनुर्धराय अस्त्राय वट। ॐ वासुदेवाय नमः। ॐ शङ्कर्षणाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ आहवनि कुण्डस्य दक्षिणे द्वादशाङ्गुलायामं द्वादशदर्भ विनिर्मितकूर्चं ब्रह्मानन्दन्मन्त्रेण वाक्या चतुर्मुखं भजद्वन्द्वं साक्षमालाकमण्डलं गिरासमेतं हैमावं ब्रह्मानन्दत्र चिन्तयेत्। ॐ गं ब्रह्मणे नमः। त्वं ब्रह्मा भव। इदमाचनमिष्टाढ्यैः सम्पूर्णार्चनमस्तु। आज्यपात्रमात्मनः पुरतः संस्थाप्य द्रावितकालितमाज्यौ आज्यपात्रे ॐ अं विष्णवे नमः इति निरूप्य आप्याय श्वेत्यभिमदनीराजनं कृत्वा तामग्नौ विसृज्य आज्यस्थानीं वरदः कृत्वा अङ्गारानग्निना संयोज्य हृदयग्राभ्यां पवित्राभ्याम् अङ्गुष्ठानामिकाभ्यां मूलेन पुनराघारं च निरुत्थूय पवित्रग्रन्थिं विसृज्य अपस्पृष्ट्वा प्रागग्रान् प्रहृत्य आज्यं सुरभिमुद्रयामृतीकृत्य दर्भाष्टकैः पिधाय चक्रमुद्रां दर्शयेत्। दृक्ष्रुवौष्णोदकेन प्रक्षाल्य दर्भपञ्चकुदकूर्चेन दृक्ष्रुवयोः मूलं मूलेन मध्यं मध्येन ॐ ॐ वैराग्याय ॐ हं सदाशिवाय स्वाहा ॐ ॐ तन्तमौनाय स्वाहा ॐ पृथिव्यप्तेजो वायुराकाशात्मभ्यो भद्रम स्वाहा ॐ नमः जीवात्मने स्वाहा ॐ ब्राह्मण्यमण्डलाय स्वाहा ॐ तां सोममण्डल। ॐ स्वाहा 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 मध्ये मध्ये मात्रादानविदं स्वाहा मङ्गलनीराजनविदं ग्रहाण स्वाहा सर्वोपचारान् ग्रहाण स्वाहा। नमस्तुभ्यं भगवते भक्ताभीष्टप्रदायिने अस्मिन्नग्नौ सन्निधत्स्व पूजामपि गृहाण मे सप्तकुण्डादिमन्त्रैः मूर्तिमन्त्रैश्च यथा सम्भवम् आज्याहुतिं घोषेद् అతిథేన మన్యత్వా. అందరూ మీకు ఇచ్చినటువంటి ద్రవ్యాన్ని 3 వేళ్లతో కొద్ది కొద్దిగా పక్కకు పెడుతూ ఉండండి. హవన కార్యక్రమాన్ని మూడవంతర హవన కార్యక్రమాలు జరుపుకొని ఆ తర్వాత పచ్చి హవనం ప్రాయశ్చిత్త హవనంతో పూర్ణాహుతి కార్యక్రమంతో మనం భగవతే వాసుదేవాయ స్వాహా ఓం నమో భగవతే వాసుదేవాయ స్వాహా ఓం నమో భగవతే వాసుదేవాయ స్వాహా ఓం నమో భగవతే వాసుదేవాయ స్వాహా। ॐ नमो भगवते अनन्ताय स्वाहा। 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 ॐ श्रीं श्रियै स्वाहा। ॐ अं विष्णवे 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 स्वाहा। ॐ श्रीं श्रियै ॐ श्रीं श्रियै स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ श्रीं श्रियै स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ श्रीं श्रियै स्वाहा। ॐ श्रीं श्रियै स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ श्रीं श्रियै स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ श्रीं श्रियै स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ ॐ भूं भूम्यै स्वाहा। ॐ नमो भगवते वराहाय स्वाहा। ॐ भूं भूम्यै स्वाहा। ॐ भगवते वराहाय स्वाहा। ॐ भूं भूम्यै स्वाहा। ॐ नमो भगवते वराहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय जय जय लक्ष्मी नृसिंहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वाहा। जय जय लक्ष्मी नृसिंहाय स्वाहा स्वाहा। जय जय लक्ष्मी नृसिंहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वाहा। जय जय लक्ष्मी नृसिंहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वाहा। जय जय लक्ष्मी नृसिंहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वाहा। जय जय लक्ष्मी नृसिंहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वाहा। जय जय लक्ष्मी नृसिंहाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वाहा। जय जय लक्ष्मी नृसिंहाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात् स्वाहा। ॐ भूवराहाय विद्महे हिरण्यगर्भाय धीमहि तन्नः क्रोडः प्रचोदयात् स्वाहा। ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णवक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ वज्रणखाय विद्महे तीक्ष्णदग्गुष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ भूस्वाहा। ॐ अतिथेन्वग्रस्ताः अनवदेन्वग्रस्ताः सरस्वतेन्वग्रस्ताः देवकवितप्रातावीः प्राणानायम्याम् प्रसुवाचरुणानुसूक्तेन षोडशाहुतयः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् भूमिं विश्वतो भूत्वात्यरित्यधाङ्गलग् स्वाहा। देवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः यदन्नेनातिरोहति स्वाहा। एतावानस्य महिमातोऽध्यायागस्वपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि स्वाहा। पादोर्ध्व उदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामद शासनानशने अभिस्वाहा। तस्मात् विराडजायत विराजो अधिपूरुषः जनातोऽत्यर्च्यता पश्चाद्भूमिमधो परस्वाहा। पुरुषेण हविषा देवाजज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इध्नः शरद्धविस्वाहा। सप्तास्यासं परिजयः त्रिसप्तलमिदः कृताः देवायज्ञतन्वाना अबद्धं पुरुषं वदग् स्वाहा। यज्ञं बर्हिः प्रौक्षन् वृषं दातवक्रतः तेन देवा अजदन्ता साध्यारुषयस्य स्वाहा। तस्मात् यज्ञात् सर्वतः दत्तामानि जज्ञिरे छन्दागुं जज्ञिरे तस्मात् यजस्तस्मादजायत स्वाहा। तस्मादश्वा अजायन्ता जेकेचो भयादतः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावय स्वाहा। संयततुः कथिधाव्यकल्पयन्नाम खङ्किमत्यगो बाहो कावोरोपादामुच्येते स्वाहा। ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू ततस्य यद्वैश्यः वध्यागुं शूद्रो अजायत स्वाहा। चन्द्रमामनतो जातः चक्षोः सूर्यो अजायत मुखाचिन्वानि रूपाणि विजित्य लीलः नामानि कृत्वा भिवदनियथास्ते स्वाहा। माता पुरस्ताज्जमुदा जहारा शक्रः प्रविद्वान् गजदस्ततस्तः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अजनाय विद्यते स्वाहा। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सदन्ते प्रपूर्वे ताभ्यासन्ति देवा स्वाहा। अध्यस्तम्भूत ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ विष्णोन्नकं वीर्याणि प्रवोचं यः पार्थिवानि विममेन जागुं तयोत्कपायदुत्तरगो ततस्तं विचक्रमाणस्त्रेतोर्गायो विष्णो नराणपति विष्णो पृष्ठपति विष्णोऽन्यत्रे एतो विष्णोऽद्योरथ विष्णो ध्रुवपति वैष्णवपति विष्णवे स्वाहा। प्रियमभिबाधो अस्यां नरो यत्र देवजपो वदन्ति गुरुक्रमस्तहिबन्धुरित्था विष्णोः पदे परमे मध्य उत्थ स्वाहा। प्रतद्विष्णस्तवते वीर्याय मृगो न भीमः कुजनो गिरिष्ठाः यद्योनिषत्रिजविक्रमनीजो अधिक्षयन्ति भुवनानि विश्वा स्वाहा। देवा अवन्दनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तनामभिस्वाहा। विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वागुंसुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मान् धारयन् स्वाहा। कर्माणि पश्यत यतो व्रतानि पश्यते इन्द्रस्य युज्यस्तथा स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह स्वाहा। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्द्याजङ्गामश्वं पुरुषारहं स्वाहा। अश्वपूर्वां रथवध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी दधतां स्वाहा। स्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं स्वाहा। चन्द्रां प्रभासां यतथा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेणुद्यतां त्वां वृणे स्वाहा। वर्णे तपसोति जातो वनस्पतिस्तपवृक्षोत बिल्वः तस्य फलानि तपसारदन्तु माजान्तराजाश्च बाह्या अलक्ष्मी स्वाहा। उपैतुमां देवदकः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे स्वाहा। विवासाबलाञ्ज्यस्थामलक्ष्मीर्नाशयाम्यहम् अभूतिमसवर्धिं च सर्वाग्निर्नत मे गृहात् स्वाहा। गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गलीशीं ईश्वरीं सर्वभूतानां तामिवोपह्वये श्रियं वर्धमात्रियं वाचे मे कुले मातरं पद्ममालिनीं स्वाहा। स्वयन्तस्निग्धानि चिक्लीतवस मे गृहे चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह स्वाहा। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहान् विद्येयं पुरुषानहं स्वाहा। देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थे ते देव्यतिदेव्यमन्नादमन्नाद्याजादधे स्वाहा। आयन्नो पृष्णिरक्रमीदधनिर्मातरं पुनः पितरं च प्रयं स्वः स्वाहा। श्रद्धावविराजिते वाक्पतङ्गागजस्त्रिये प्रत्यस्य वहद्युभि स्वाहा। अस्य प्राणादपानस्यं निस्तरजिरोचनाव्यख्यन्महि तत्स्वः स्वाहा। कृतः परोपमन्युनायतवत्या सुकल्पमग्ने तत्तव पुनस्वोद्दीपयामि स्वाहा। यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वजे आदित्या विद्वेतद्देवावदवच्च समाभरन् स्वाहा। देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितृणां श्रोत्रं चक्षुर्मनः स्वाहा। आरो देवी मह्यङ्गी महोधरणी महोद्यतिष्ठत शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी स्वाहा। इन्द्रपत्नी व्यापिनी तरति च ह्या वायुमती जलजयनी प्रियं धाराजा दत्यन्तोपरिमेदिनी स्वाहा। गङ्गाजा विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां। लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां स्वाहा। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि आदिपत्यैः पयस्पतिरन्तिराजानोऽस्तु स्वाहा। ध्रुवादिशां विद्युपत्यघोरात्ये जानाथा यामलोका स्वाहा। बृहस्पतिर्वातविश्वोतवादिस्तम्भुवानावाताभिनो गृह्णन्ति स्वाहा। विश्वम्भो दिवो धरुणः पृथिव्या अस्ये जाना जगतो विष्णुपत्नी स्वाहा। भूतिशिवानो अश्वतिरुपस्थे स्वाहा। ॐ महादेव्यै च विद्महे श्रीभूतख्यै च धीमहि तन्नो नीला प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीलाः प्रचोदयात् स्वाहा। ॐ भूस्वाहा भुवस्वाहा स्वस्वाहा भूर्भुवस्वाहा। ॐ अदितें नमस्ताः सरस्वतीं नमस्ताः प्राणानाजम्य सपरिवारेभ्यः स्वाहा। रुद्राय सपरिवाराय स्वाहा। उपस्पृश्य ॐ नारदादिमुनिभ्यः सपरिवारेभ्यः स्वाहा। योगेभ्यः सपरिवारेभ्यः स्वाहा। ॐ सर्वदैवदैतेभ्यः सपरिवारेभ्यः स्वाहा। राजपते सपरिवाराय स्वाहा। निररुदे सपरिवाराय स्वाहा। राजपते सपरिवाराय स्वाहा। ॐ वायवे प्राणाधिपते सपरिवाराय स्वाहा। धनाधिपते सपरिवाराय स्वाहा। ॐ ईशानाय पशुपते सपरिवाराय स्वाहा। गणाधिपते सपरिवाराय स्वाहा। ॐ त्रिदाक्षाय गणाधिपते सपरिवाराय स्वाहा। गणाधिपते सपरिवाराय स्वाहा। गणाधिपते सपरिवाराय स्वाहा। ॐ सुमुखाय गणाधिपते सपरिवाराय स्वाहा। दीक्षिताय गणाधिपते सपरिवाराय स्वाहा। ॐ पूर्णाय सपरिवाराय स्वाहा। दाक्षाय सपरिवाराय स्वाहा। ॐ वामनाय सपरिवाराय ॐ आनन्दाय सपरिवाराय स्वाहा। ॐ सकाय सपरिवाराय स्वाहा। ॐ वीरसेनाय सपरिवाराय स्वाहा। सपरिवाराय स्वाहा। ॐ सम्भवाय सपरिवाराय स्वाहा। सपरिवाराय स्वाहा। ॐ चण्डाय सपरिवाराय स्वाहा। सपरिवाराय ॐ भद्राय सपरिवाराय स्वाहा। सपरिवाराय ॐ जयाय सपरिवाराय स्वाहा। ॐ धात्रे सपरिवाराय स्वाहा। ॐ भगवद्गीतेभ्यः सपरिवारेभ्यः स्वाहा। श्रीविष्णुमाधुरेभ्यः सपरिवारेभ्यः स्वाहा। एवं परिवार होमम् आज्यमिश्रतिलारद्रव्यैः केवलजलेर्वामन केवलमाज्येन वा उक्त्वा अदितेन नमस्ताः सरस्वतेन नमस्ताः। बाजं गट्टिबेनु दुर्गते कुकुडाण्डप्रमाणं प्राणानायतीय। गायान्त्यां शुभतिथौ यथा सङ्कल्पिता हवनकर्मणि मन्त्रतन्त्रस्वरवर्णन्युनाग्रेण प्रायश्चित्तार्थौ अतो देवधूप्तेन मूलमन्त्रेण पञ्चोम्रियद्भिः आद्याहुतिर्होते अदितेन पश्यन्त्वा ॐ अतो देवा अनन्तनो यतो विद्युर्विचक्रमे पृथिव्या सप्तनामभिः स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् तमोढवस्य वागुं सुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। कर्माणि पश्यत यतो व्रतानि पश्यतेन्द्रस्य गित्यसखा स्वाहा। तद्विष्णो परमं पदं तदा पश्यन्ति सूरयः दिवीव चक्षुरात जग् स्वाहा। भुञ्जवोजाग्रवागुं सत्यमिन्धते विष्णोर्यः परं स्वाहा। ॐ स्वाहा। ॐ शौनोप्राय प्रवीक्यात्मने स्वाहा। यां नमः प्रागूढात्मने स्वाहा। ॐ वातोप्रायुट्यात्मने स्वाहा। प्राय सर्वात्मने स्वाहा। ॐ भूस्वाहा भुवः स्वाहा स्वाहा भुवः स्वाहा। अदितेन नमस्ताः सरस्वतेन नमस्ताः प्राणानाजम्य। श्री भगवतो देवथं सकल देवता तृप्त्यर्थं पूर्णाहुति होमं करिष्ये। पूर्णाहुति द्रव्यमभ्यस्य वाद्यम् आज्येनाभिहार्य एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश। द्वादश सप्तदे अग्ने समिधः सप्त जिह्वा सप्तर्भयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वादयन्ति सप्तजो वीरावृणस्व घृतेन इदं विष्णुर्विचक्रमे लोके हविर्फलं यज्ञये घुदाति। कान्दन्वयोपमाद्याय कर्म ब्रह्मस्वरूपे वर्गापवर्गरूपाय यज्ञेजाय नमो नमः। शङ्खचक्रधरं देवं किरीटादिविभूषितम् अग्निमण्डलमध्यस्थं ध्यायेत् यज्ञपतिं हरिं ततः अग्निस्तं भगवन्तं अर्घ्यगन्धपुष्पधूपदीपवर्गैर्भ्यर्चयेत्। सर्वैस्तपूर्वैराचार्यैः तत्सुकायास्तु मङ्गलम्।